शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य विघ्नदवक्राद्या पारिषद्या वरश्चतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तिपौत्रमकल्मषं पराशरात्मजं वन्दे शुगदातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय सिद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धना विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभिभाषत किमेकं देवदं लोके किं वाप्येकं परायणं स्तुवन्तकं कमर्चन्दं प्राप्नुयुन्मानवाशुभम् को धर्मः सर्वधर्माणां भवतः परमो मदः किं च परिमुच्यते जन्तु जन्मसंसारबन्धनात् जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवं नाम सहस्रेण पुरुषं सददोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्त्वमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवं नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानात्कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मदः यद्भक्त्या पुण्डरीकाक्षं स्तवैरक्ष्यं नरश्चतः परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं व्यपरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवदं देवदानां च भूतानां यो व्ययपिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षे तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयावहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः तुसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् केशवः पादौ मे पादौ जङ्घे नारायणो मम माधवो मे कटिं पादौ गोविन्दो गुह्यमेव च नाभिं विष्णुस्तु मे पादौ जठरं मधुसूदनः पुरस्त्रिविक्रमः पादौ हृदयं पादौ वामनः श्रीधरः पादौ मे कण्ठं ऋषिकेशो मुखं मम पद्मनाभस्तु नयने शिरो दामोदरो मम एवमेतानि नामानि जपकाले विशेषतः विन्यस्येदात्मरक्षार्थं सर्वमङ्गलसिद्धये अस्य श्रीविष्णुदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुदिबीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खबृन्दकीचक्रीतिकीलकं
शाङ्गधन्वागदाधरैत्यश्रं रथाङ्गवाणिरक्षोभ्यैरि नेत्रं तुसामसामगस्सामेदि कवचम् आनन्दं परब्रह्मेदि योनिः ऋदुसुदर्शनकालगिरि दिग्बन्धः श्रीविश्वरूपैरि ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणिमिलत्सैकदे मौक्तिकारा मालाभक्तासनस्तस्फटिकमणिनिभैर्मौक्तिके मण्डिताङ्ग शुभ्रैरभ्रैरभ्रैरुपरिविदिजिते मुक्तपीयूषवर्षैरानन्दीनं पुनीयादरनलियदा शङ्खपाणिं मुकुन्दः भूपादौ यस्य नाभिव्यदसुरनिलक्षं च सौर्यक्षनेत्रे कर्णावाशा शिरोदोर्मुखमविदहनो यस्य वाष्पेयमग्निः अन्तस्थं यस्य विश्वं सुरनरगो भोगि गन्धर्वदैत्यक्षित्रं रम्यमेनं त्रिभुवनवंशं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिगृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासितान्तं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षिक्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुभूतादिन्दिभिरव्ययः सम्भवो भावनो भर्ता प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दादा विधादादादोत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुष्पष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रबोधस्त्रिगुप्तामपवित्रं मङ्गलं परम् ईशानं प्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षकृतकृतिरात्मवान् सुरेशशरणं शर्म विश्वरेदा प्रजाभवः अहः संवत्सरोऽव्याळप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिसर्वादिरच्युतः वृषागविरमेयात्मा सर्वयोगविनिःसृतः वसुः वसुमना सत्यः समात्मा संविदः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो विभुषिरा विभ्रुर्विश्वयोनिः अमृतः शाश्वतस्ताणुर्परारोहो महादपः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः धर्माध्यक्षकृतार्धः चतुरात्मा चतुर्व्यूहः चतुर्दंष्टः चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदार्यः अनघो विजयो चेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः सुचिरोज्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः
वीर्यो वैद्यः सदा योगी वीरः माधवो मनुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनुद्देश्य बहुश्रीमानमेयात्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गिरिः अनिरुद्धप्सुरानन्दो गोविन्दो गोविदाम्बदिः मरीचिर्दमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभश्रुतपा पद्मनाभः प्रजापतिः अमृतिः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अधो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुदमोधामः सत्यः सत्यपराक्रमः निमिषो निमिषस्वज्ञी वाचस्पतिरुदारधीः अग्रणीग्रामणि श्रीमान्यायो नेता समीरणः सहस्रमुद्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो नवृत्तात्मा संवृतः सम्भ्रमर्दनः अहसंवर्तको वह्निरनिरोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुग्गिभुः सत्कर्ता सत्कृतः साधु जघ्नुन्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टगच्छुचिः सिद्धार्थसिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः वृषाली वृषभो विष्णुर्विषभर्वा विशोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपशिविनिष्टप्रकाशनः ओजस्तेजोदुदितरप्रकाशात्मा प्रतापनः हृदस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशशबिन्दुः औषधं जगदस्येनुः सत्यधर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैगमायो महाशनः अदृश्यो विक्तरूपच्च सहस्रज्जिदनन्दजित् इष्टो विशिष्टशिष्टेष्टशिखण्डी नक्षो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुः महीधरः अच्युतप्रदितप्राणप्राणदो वासवानुजः अवाप्निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्धधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरशौरिर्जनेश्वरः अनुकूलश्च दावर्तः पत्नी पद्मनिवेशनः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अदुरशनभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवात्समितिं जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देवश्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गगनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्थिः परमस्पष्टस्तुष्टपुष्टशुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषप्राणप्राणदप्रणवपृदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरघोक्षजः ऋतुसुदर्शनः कालः परमिष्ठीपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मयोगो महामकः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञयुज्यो महेज्यच्च क्रतुः सत्रं सदाङ्गिरिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुहृदः सुमुखः सूक्ष्मः सुघोषः सुगतः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वावनः स्वपशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भोदनेश्वरः धर्मगुद्धर्मकृद्धर्मी सदस्सक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः व्यवस्थिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः
आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कविभ्यो भूरिदक्षिणः सोमवोमृतपः सोमः पुरुजित्पुरुसप्तमः विनयो जय सत्यसन्तो दाशार्हः सात्वदाम्पतिः जीवो विनयिता साक्षी मुकुन्दो मिदविक्रमः अम्भोनिधिरनन्दात्मा महोदतिशयों तदः अजो महार्घस्वाभाव्यो जिदामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिराचार्यकृतज्ञो मेदिनीपतिः कृपदस्त्रिददासाक्ष्यो महाशृङ्गकृतान्दवित् महावराहं गोविन्दसुषेणकनकाङ्गदी गुह्यो व्यभीरो गहनो गुप्तचक्रगदाधरः वेदास्वाङ्गोजितकृष्णो दृढः सङ्कर्षणोच्चितः अरुणो वारुणो वृषः पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुगतिसप्तमः सुधन्वाखण्डभरसुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगस्सामनुद्वाणं भेषजं भिषज सन्न्यासवृक्षमशान्तो निष्ठाशान्तिपरायणः शुभाङ्गशान्तिदसृष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषभप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमदाम्बरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीगणश्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्पङ्गश्च दानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंशयः उद्दीर्णः सर्वदक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोगशोगनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मिदविक्रमः कालनेमिनिहावीरशौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवकेशिहा हरिः कामदेवः कामबालः कामी कान्तकृदागमः अनिर्देश्य विष्णुवीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्ञा महायज्ञो महाकविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णं पूरयिदा पुण्यं पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुवेदा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सत्यदिः सत्कृतिः सत्ता सद्बोधिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूदा वासो वासुदेवः सर्वासुनिलयो नलः दर्पहादर्पदो दृप्तो दुःखरोधावराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः एको नैकः सवगक्किं तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्छन्दनाङ्गिदिः वीरहाविषमशून्यो कृदाशीरजलच्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधावेदयोधन्यः सत्यमेधाधराधरः तेजो वृषोद्विधिधरः सर्वशस्त्रभृदाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकसिंहो यदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गदिः चतुरात्मा चतुर्भाव चतुर्वेदविधेयवान् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः श्रुतं दुस्तं दुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभिः सर्वभागीश्वरेश्वरः
महाहृदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दपर्जन्यपावनो निलः अमृतांशो मृदवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदसिद्धः शत्रुजिच्छत्रुदावनः निगृधोदुम्बरो स्वस्तच्चाणूरान्ध्रनिषूदनः सहस्राक्षिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनको चिन्त्यो भयकृद्भयनाशनः अनुग्रहकृत्कृशस्तूरो गुणभृन्दुर्गुणो महा अधृतस्वाधृतस्वास्य प्राक्वाशो वंशवर्धनः भारकृत्कथितो योगी योगीशः सर्वगामदः आश्रमश्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिदादमः अपराजितसर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होर्हप्रियप्रीतिवर्धनः विहाय सगतिर्ज्योतिःसुरुजिर्हुदबुद्धिपुः विविर्विरोचनः सूर्यः सविदारविलोचनः अनन्तो हुदभुक्भोक्ता सुगतो नैकचौग्रजः अनिर्विण्णः सदा लोकाधिष्ठानमद्भुतः सनात्सनातनतमः कविः कविरव्ययः स्वस्तिनः स्वस्तिकृत् स्वस्तिक् स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रमोज्जितशासनः शब्दादिगः शब्दसखः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वेदभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्दो जीवनपर्यवस्थितः अनङ्गरूपो नन्दसृजितमन्युर्भयावगः चतुरश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूभुवो लक्ष्मीसुवीरो रुजिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दादा पुष्पहासप्रजाहरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवपणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः उद्भुवस्वस्थरुस्तारः सविदा प्रपितामहः यज्ञो यज्ञपतिरज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादयैव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनसृष्टाक्षितीशः पावनाशनः शङ्खवृन्नन्दगी चक्री शार्गधन्वागदाधरः दधाङ्गवाणिरक्षोभिः सर्वप्रहरणायुधः सर्वप्रहरणायुधौ नमयति वनमाले गितिशाङ्गी शङ्खी चक्री जनन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गितिशाङ्गी शङ्खी चक्री जनन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गितिशाङ्गी शङ्खी चक्री जनन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् इदं शृणुयात् नित्यं यच्छादिपरिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेह जमानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योधनसमर्थस्य शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी च अर्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजा भक्तिमान् यस्य दोग्धाय शुचित् सद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तये यशः प्राप्नोति विपुलं व्याधिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेज च विन्दति भाग्यरोगो धृतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् गन्धो मुच्येद बन्धना भयान्मुच्येद भेदस्तु मुच्येदावन्नावद दुर्गाण्यतिरदत्याशु पुरुषः पुरुषोत्तमः स्तुवन् नाम सहस्रेण नित्यं भक्तिसमन्वितः
वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वभावविशुद्धात्मा याति ब्रह्मः सनातनः न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येदात्मसु रक्षान्ति श्रीहृदिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्वैस्यचन्द्रार्कनक्षत्राघं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सजराजरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं हृदि वासुदेवात्मकान्याः क्षेत्रं क्षेत्रज्ञयैव च सर्वागमानमाचारप्रथमं परिकल्प्यते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगं नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्मजः वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णो व्यासेन कीर्तितं पठेद्दीक्षित् पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगदप्रभुमव्ययम् अजन्ति ये पुष्कराक्षं न देयान्ति पराभवम् न देयान्ति पराभवम् नमः इति पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भवजनार्दनः यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन शोकेन स्तुतयेव न संशयो नमः इति वासनात् वासुदेवस्य वासिदं भुवनत्रयं सर्वभूतदि वासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डिते नित्यं श्रोतुमिच्छाम्यहं प्रभो श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वराननं नमः इति नमोऽस्त्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मयं मम अनन्याच्छिन्दयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णा शिथिलाक्षभेदा घोरेषु च त्यागिषु वर्तमाना संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनस्सेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि।